प्रियमित्राणि नमः संस्कृताय स्वागतमस्ति भवतां भवतीनां च अद्यतन समाचार श्रृंखलायां सम्प्रति वार्ताः श्रूयन्ताम्। कर्णाटके प्रधानिना निर्वाचन प्रचारः। शिवमोगा लोकसभा निर्वाचने अधिकस्थानानां विजयस्य अपेक्षया ध्येयेन युक्तः प्रधानी मोदी सोमवासरे आगच्छत्। कर्णाटकस्य पूर्वतन मुख्यमन्त्रिणो मातृक्षेत्रं तथा तस्य पुत्रः लोकसभा क्षेत्राय अभ्यर्थिरूपेण घोषितः। तत्र भारतीय जनता पक्षस्य कार्यकर्तॄणां बृहति समावेशे प्रधानी श्री नरेंद्र मोदी भागं अकरोत्। लोकसभाया निर्वाचनस्य दिनांक घोषणानन्तरं कर्णाटक राज्ये एषः प्रथमः प्रवासः प्रधानिनो मोदी वर्यस्य। शनिवासरे राज्यस्य कलबुर्गी नगरे बृहन् समावेशः समजनि। अस्यां सभायां 1 लाख जनानां समावेशः आसीत्। 5 लोकसभा क्षेत्राणां सांसदाः शासकाः कार्यकर्तारश्च समावेशेऽस्मिन् भागं गृहीतवन्तः। वेदिकायां प्रधानिना मोदिना सह निर्वाचन अभ्यर्थिना बीवै राघवेन्द्रः, गायत्री सिद्धेश्वरः, कोट श्रीनिवास पूजारिः, ब्रिजेश चौटश्च आसन्। भारतीय जनता पक्षेण 10 वर्षे कृत विकास विषये अवादित मोदी प्रिय श्रोतारः अग्रेसरामि। लोकसभा निर्वाचनं घोषितम्। नवदेहली समग्रे भारते लोकसभा निर्वाचनायोगेन घोषितम्। अप्रिल मासस्य 29 दिनयोः मे मासस्य 7 त्रयोदश विंश पंचविंश दिनेषु जून मासस्य प्रथमे दिने च तत्र तत्र मतदानं भविष्यति। मतगणना जून मासस्य 4थे दिने सर्वत्र भविष्यति। तस्मिन्नेव दिने प्रायः घोषयिष्यति। भारतीय जनता पक्ष नेत्रिका एनडीए समवाय एकत्र कांग्रेस पक्ष नेत्रिका INDIA समवायः एकत्र। उभाभ्यां समवायाभ्याम् अन्ये केचन पक्षरहिताः केचन स्पर्धिनः इति अभ्यर्थीषु बाहुविध्यम् अस्ति। प्रजाः कान् चेष्यन्ति इति द्रष्टव्यम्। निर्वाचन संहिता घोषिता। इतः परं देशे धनं वा वस्तूनि वा नयन्तः परीक्षा गोचरी भविष्यन्ति। 50,000 रूप्यकेभ्यो अधिकं धनं नयद्भिः तत्कारणं निवेदनीयं भविष्यति। कर्णाटक राज्ये जलाभावो वर्तते। यदि शीघ्रं वर्षाः न भविष्यन्ति तर्हि जनाः पिपासा पीडिताः कथं मतदाने उत्साहेरन्। अतो भगवन्तं प्रार्थयामहे शीघ्रं मेघान् प्रेर्य वृष्टिं प्रभुतां कारय इति। सर्वे पक्षाः विविधां प्रदर्शनेन मतदातॄन् आकर्षितुं वाञ्छन्ति। प्रजाः सम्यक् आलोच्य राष्ट्रहितं लक्ष्यीकृत्य मतं ददीरन्। धनं दत्त्वा मतं लब्धवन्तो भ्रष्टाचारेण 10 गुणं लाभं कर्तुं वाञ्छति इति न विस्मर्तव्यम्। अभ्यर्थनीनां चारित्रं परिवेक्ष्य सच्चरित्रान् एव प्रजाः निश्चिनुयुः। मतदानं सर्वैरपि अर्हैः कर्तव्यम्। तत्र कर्तव्यलोपो मा भूत्।
प्रलोभनं दूरीकरणीयं प्रचारस्य कृते स्थलानां विरूपीकरणं सर्वथा निषिद्धम् स्पर्धिवे अनावश्यको व्ययो नैव कर्तव्यः व्ययम् इति न उल्लङ्घनीयः केनापि प्रतिस्पर्धिनां वैयक्तिकी व्यक्तिकी निंदा न कर्तव्या एवं निर्वाचनं निर्दोषं निष्कलंकं च प्रचलतु इति आशास्महे। श्रोतारः अग्रे सदा भयोत्पादन संघद्वयस्य निषेधः नवदेहली कारागृहे विद्यमानस्य भयोत्पादकारोपिणो यासीन मलिकस्य नेतृत्वं जम्मू काश्मीर लिबरेशन फ्रंट JKLF संघटना 5 वर्षकालं निषिध्य केन्द्र सर्वकारः आदिशत् न्यायबाह्य कार्येषु प्रवृत्तम् इति आरोपे JKLF संघटनया सह जम्मू काश्मीर पीपल्स फ्रीडम लीग सह तस्य संबद्धः JKPL यूकफ शेख नृतकस्य JKPL गुलाम मोहम्मद खान याकूब शेख नृतकस्य याकूब शेख नेतृकस्य JKPL संघटनाः अपि प्रत्येकम् अधिसूचनायां निषेधः कृतः। एताः उग्रवाद प्रत्येकतावादयोः उत्तेजनां कुर्वन्ति स्म इति सूचितवान् गृहसचिवः अमित शाह वर्यः। देशस्य भद्रता सार्वभौमत्वं समग्रता एताभ्यः बाधां कर्तुं यः कोऽपि प्रयत्नं करोति चेदपि कठिनक्रमाः स्वीकरिष्यन्ति। उग्रकार्याणि रोद्धुं मोदी सर्वकारः बद्धो वर्तते। भयोत्पादनं विरुद्ध शून्यसहिष्णुता नीतिः अनुष्ठीयते इति जागरां प्रादात्। श्रोतारः अग्रे सरामः। यदुवीर महाराजाय स्वागतं मैसूरुः अत्र लोकसभायाः सदस्यत्वं प्राप्तुम् अभ्यर्थिरूपेण घोषितः श्री यदुवीर कृष्णदत्त चामराज ओडेयर महाराज प्रचारम् आरभत। प्रथमदिने महाराजः केतमारनहल्ली प्रदेशम् अगच्छत्। प्रजाः तस्मै अभूतपूर्वं वैभवोपेतं स्वागतं व्याहरन्। महाराजस्य अभिमानिनो राजवंशेन कृतां प्रजासेवां स्मरन् पक्षभेदं परित्यज्य यदुवीर महाराजः सर्वैः समर्थनीयः इति अभिप्रायः प्रकटितः। प्रिय श्रोतारः अग्रे सरामः। पुत्रीय चिटिकायाः निराकरणं भाग्यनगरं हैदराबाद कुतूहलकारिणी सन्निवेशे भारत राष्ट्र समितेः मुख्य के चंद्रशेखर रावः स्वस्य पुत्रे विधान परिषद सदस्याय अस्मिन् लोकसभा निर्वाचने निजाबाद क्षेत्रे चिटिका प्रदानं निराकरोत्। लोकसभा निर्वाचनाय भारत राष्ट्र समिति पक्षेण स्पर्धालूनां पट्टिकां पक्षस्य कार्यालये केशी राव व्यमोचयत्। निजाबाद क्षेत्राय पूर्वतनाय शासकाय BG रेड्डी वर्याय चिटिकां प्रादात्। निजामाबाद क्षेत्रात् 14/2/2000 वर्षे स्पर्धित्वा कविता कांग्रेस अभ्यर्थिनं मधु यास्की गौडं विरुद्ध व्यजयत्। 19/2/2000 वर्षे भारतीय जनता पक्षस्य अभ्यर्थिना मधुपुरी अरविन्देन पराभवं प्राप्नोत्। पक्षाय लिप्तं कुटुंब पक्ष इति पट्टिकां निष्कासयितुं क्रमोऽयं स्वीकृतः स्यात् इति कथ्यते। श्रोतारः अग्रे सरामः। पाकिस्ताने भगत पुण्यतिथे लाहौर लवपुरम स्वातंत्र्य योधानां भगत सिंह राजगुरु सुखदेवानां 93तमाये पुण्यतिथये योग्यां भद्रता व्यवस्थां कुर्वन्तु इति पाकिस्तानस्य न्यायालयं प्रति आवेदना प्रदत्ता। शादमन चतुष्के मार्च 23 शनिवासरे योधानां स्मरण कार्यक्रमः समायोजितः। कार्यक्रमे या कापि अहितकरी घटना यथा न भवेत् तथा कर्तुं वाक्थ्रू द्वाराणि योजयितुं सर्वकाराय
सर्वकाराय निर्देशनं दद्यात् इति भगत सिंह स्मारक संघेन पाकिस्तान देशस्य लाहौर उच्च न्यायालये आवेदना समर्पिता। ब्रिटिशा 31+9 वर्षे मार्च 23 दिने भगत सिंहं तस्य सहचरौ राजगुरु सुखदेवौ च शाद्मन् चतुष्के उद्बन्धन दण्डेन न अमारयत्। तद्दिने वरिष्यमाणाय पुण्यतिथि आचरणाय उग्रगामिभिः भयाकारिकाः आगच्छन्यसन्ति। अतः आवेदनार्पिता पाकिस्तानस्य पंजाब सर्वकारः अस्माकम् आवेदनां न अमानयत् इति भगत सिंह मेमोरियल फाउंडेशन इति अस्य न्यायवादी इम्तियाज कुरैशी आवेदनायाम् असूचयत्। श्रोतारः अग्रे सरामः। क्रिकेट संस्थया सम्मानं चेन्नई भारतस्य परतया 100तमीं स्पर्धां क्रीडित्वा 500 स्तोभान् साधितवन्तं मान्त्रिक स्पिनर रविचंद्रन अत्र तमिलनाडु क्रिकेट संस्थया सवाजिता संस्थेयं 50 सुवर्ण नाणकानि 1 कोटि रूप्यकाणि च प्रदाय एतं सम्मानयत्। कार्यक्रमेऽस्मिन् वल्लकन्दुक क्रीडायाः दिग्गजाः बीसीसीआई अध्यक्ष रोजर बिन्नी, पूर्वाध्यक्ष एन श्रीनिवासन, अनिल कुंबले च आसन्। श्रोतारः अग्रे सरामः। पुनः होशबाले सरकार्यवाहः नागपुरम राष्ट्रीय स्वयंसेवक संघस्य सरकार्यवाहो भूत्वा पुनश्च दत्तात्रेय होशबाले चितो वर्तते। राष्ट्रीय स्वयंसेवक संघस्य प्रधान कार्यालये प्रवृत्ते अखिल भारतीय प्रतिनिधि सभायां होशबाले दत्तात्रेयः सरकार्यवाहं 24-27 पर्यन्तं पुनश्च कृतं वर्तते। श्रोतारः इति मुख्यवार्ता वर्तते। अग्रे सरामः। WPL-RCB विजयः नवदेहल्यां भानुवासरे प्रवृत्तायां WPL द्वितीयावृत्तेः अन्तिमस्पर्धायां रॉयल चैलेंजर्स बेंगलुरु महिलागणः दिल्ली कैपिटल्स गणं विरुध्य 8 स्तोभानां रोचकं जयं प्राप्नोत्। तद्द्वारा RCB पुरुषगणेन असाध्यं चषकं प्राप्य अभिमानं प्राप्नोत्। अस्मिन् वर्षे चषकोऽस्माकम् इति कथयताम् RCB अभिमानिनां शुभकामनायै प्रार्थनायै च फलं प्राप्तं। दीर्घकालात् पुरुषगणाय गगनकुसुमभूतं विजयस्तंभं महिलागणो प्राप्नोत्। श्रोतारः अग्रे सरामः। सोलार योजनायै 1 कोटि प्रवेशाः। नवदेहली केन्द्र सर्वकारस्य महत्वाकांक्षिणे छदि सौर योजनायै 1 कोट्यधिकानि कुटुम्बानि स्वनाम्नां पञ्जीकरणम् अकुर्वन् इति प्रधानी एक्स जाल माध्यमे विषयम् असूचयत्। PM सूर्य घर मुक्त बिजली योजना सुविधायै राष्ट्रस्य सर्वभागेभ्यः जनाः पञ्जीकरणं कुर्वन्तः सन्ति। असम, बिहार, गुजरात, महाराष्ट्र, ओडिशा, तमिलनाडु, उत्तर प्रदेश राज्येषु 5 लक्षाधिक कुटुम्बानि निःशुल्क सौर विद्युत योजनायै नाम पञ्जीकरणम् अकुर्वन्। सौर शक्ति द्वारा 1 कोटि गृहेभ्यः प्रतिमासं 30 यूनिट निःशुल्क विद्युतः प्रदानस्य 75,000 कोटि 75,000 इति
कोटि व्ययात्मिका योजना एषा वर्तते गृहोपरि स्वफलकानि संयोजयितुं केन्द्रसर्वकारेण धनसाहाय्यं करिष्यते। श्रोतारः अग्रे सरामः। संघ प्रशिक्षणे परिवर्तनम नागपुरम महाराष्ट्रम राष्ट्रीय स्वयंसेवक संघः स्वस्य वार्षिक प्रशिक्षणस्य नामधेये विषयेषु च परिवर्तनम् आनयत्। एतत् परिवर्तनं वर्षेऽस्मिन् एव कार्यपथे समानीयते इति RSS नामक संघटनायाः सह प्रधान कार्यदर्शी मनमोहन वैद्यो सूचयत्। नागपुरे मार्च 15 समारब्धायाः अखिल भारतीय प्रतिनिधि सभायाः अधिवेशनात् पूर्वं वार्तागोष्ठ्यां विषयोऽयं सूचितः। सप्ताहात्मकः प्राथमिक शिक्षा वर्गः 20 दिनात्मकः संघ शिक्षा वर्गः प्रथम वर्षस्य 20 दिनात्मकः संघ शिक्षा वर्गः द्वितीय वर्षस्य 25 दिनात्मकः तृतीय वर्षस्य संघ शिक्षा वर्गः इति पूर्वं नामानि आसन्। इतः परं प्रथम वर्षस्य शिक्षा वर्गः पक्षं यावत् चालयिष्यते। द्वितीय तृतीय वर्षस्य प्रशिक्षण वर्गयोः नाम इतः परं कार्यकर्तृ विकास वर्गः एकं द्वे इति समाहूयते। संघटनात्मके अस्मिन् युवजनता अत्यधिक प्रमाणेन भागं वहन्ती वर्तते। प्रतिवर्षं 15,000तः 17,000 पर्यन्तं प्रथमे शिक्षा वर्गे भागं वहन्ति। माकें लक्षाधिकाः तरुणाः प्राथमिक शिक्षा वर्गे भागं वहन्ति। प्रशिक्षणे भागगृहीतृभ्यः व्यवहार वर्तन विषये प्रशिक्षणस्य प्रधानोद्देशेन तृतीय वर्षस्य विषये किञ्चित् इव परिवर्तनं कृतम्। श्रोतारः अग्रे सर। पेजावर श्री उडुपी प्रवेशः सम्मानञ्च रजत पीठपुरम् उडुपी अयोध्या क्षेत्रे नूतने श्री बालराम मंदिरे 48 दिनानां मंडलोत्सवं परिसमाप्य मातृक्षेत्रम् उडुपम् आगतान् श्री पेजावर मठस्य श्री विश्व प्रसन्न तीर्थान् पर्याय श्री पुत्तिका मठेन सार्वजनिक परतया भानुवासरे सायं सभाजनं कृतम्। श्री विश्व प्रसन्न तीर्थान् पर्याय श्री पुत्तिका मठेन सार्वजनिक परतया भानुवासरे सायं सभाजनं कृतम्। श्री स्वामिनः मंगलूरु विमानस्थानकतः भक्ताः स्वागतीकृत्य रजतपीठ पुरं समानयन्। मार्गे भक्ताः मालार्पणेन स्वागतं कुर्वन्तः आसन्। उडुपी जोडुकट्टेतः संस्कृत महाविद्यालय पर्यन्तम् उद्घाटित वाहने समागतः। वाद्य वैभवेन श्री स्वामिनः रथ वीथिम् आगत्य श्री अनंतेश्वर श्री चंद्रमौलीश्वरयोः दर्शनेन श्री कृष्ण मंदिरं प्राविशन्। तत्र पर्याय श्री पुत्तिका मठस्य श्री सुगुणेन्द्र तीर्थाः श्री सुश्रीन्द्र तीर्थाश्च स्वागतं व्याहरन्। श्री कृष्णस्य दर्शनानन्तरं चंद्रशालायां गंधमाल्यादुच्चारः प्रवृत्तः। ततः राजांगणे सार्वजनिक समारंभे पुत्तिका श्रीपादाः अभिनवाञ्जनेयम् इति विरोधयुक्तं रजतफलकं प्रदाय राङ्कौशैः पुष्पवर्षणेन च सभाजयन्तः।
पेजावर स्वामिना अयोध्या विमोचनाय, पेजावर स्वामिना अयोध्या विमोचनाय श्री कृष्ण एव प्रेरणा स्रोतः, विमोचनाय अपि श्री कृष्ण एव प्रेरको भवतु। उडुपी श्री मुख्य प्राणस्य मथुरा विचारेपि कार्यं करोतु। यावच्छीघ्रं मथुरा क्षेत्रस्य विमोचनं भव कथयन्तः आशीर्वचनम् अकुर्वन् इति कथयन्तः आशीर्वचनम् अकुर्वन्। प्रिय श्रोताराध्यतन्य वार्तात्रय समाप्यते, मिलामः पुनः अभिनव वार्ताभिः सह। श्वः तावत् मङ्गलं भवतु। जयतु संस्कृतं, जयतु भारत।